श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। ॐ गणाधिप नमस्तभ्यं गणाधिपाय नमः। ॐ उमापुत्र नमस्तस्तुं उमापुत्राय नमः। ॐ अघनासन नमस्तेस्तु अघनासनाय नमः। ॐ ईशपुत्र नमस्तेस्तु ईशपुत्राय नमः। ॐ इव वक्त्र नमस्तेस्तु इव वक्त्राय नमः। ॐ मूषकवाहन नमस्तेस्तु मूषकवाहनाय नमः। ॐ कुमारगुरौ नमस्तेस्तु कुमारगुरवे तुभ्यं नमः। ॐ चतुर्दिशम नमस्तेस्तु चतुर्दिशाय नमः। ॐ एकदन्तं नमस्तेस्तु एकदन्ताय नमः। ॐ विनायकं नमस्तेस्तु विनायकाय नमः। ॐ सर्वसिद्धिप्रदायक नमस्तेस्तु सर्वसिद्धिप्रदायकाय नमः।